सहस्रपात् स भूमिग्नो सर्पतस्प्रतवात्यातिष्ठद्दशाङ्गुलम् सहस्रशीरेखा पुरुखाः पुरुखाः सहस्रशीरेखा सहस्रशीरेखा पुरुखाः सहस्राक्षाः सहस्राक्षाः पुरुखाः सहस्रशीरेखा सहस्रशीरेखा पुरुखाः सहस्राक्षाः सहस्रशीरेखेति सहस्रशीरेखा पुरुखाः सहस्राक्षाः सहस्राक्षाः पुरुखाः पुरुखाः सहस्राक्षाः सहस्रपात् सहस्रपात् सहस्राक्षाः पुरुखाः पुरुखाः सहस्राक्षाः सहस्रपात् सहस्राक्षाः सहस्रपात् सहस्रपात् सहस्राक्षाः सहस्राक्षाः सहस्रपात् सहस्राक्ष इति सहस्र अक्षाः सहस्रपादिति सहस्रपात् स भूमिं भूमिग्नौ स भूमिग्नौ सर्पतः सर्पतो भूमिग्नौ स भूमिग्नौ सर्पतः भूमिग्नौ सर्पतः सर्पतो भूमिं भूमिग्नौ सर्पतस्प्रतवा स्प्रतवा सर्पतो भूमिं भूमिग्नौ सर्पतस्प्रतवा सर्पतस्प्रतवा स्प्रतवा सर्पतः सर्पतस्प्रतवात्यातिस्प्रतवा सर्पतः सर्पतस्प्रतवाति स्प्रतवात्यातिस्प्रतवा स्प्रतवात्यातिष्ठादातिष्ठादातिस्प्रतवा स्प्रतवात्यातिष्ठाद अत्यातिष्ठादातिष्ठादत्यत्यातिष्ठद्दशाङ्गोलान् दशाङ्गोलामातिष्ठ दत्यत्यातिष्ठद्दशाङ्गोलाम् आतिष्ठद्दशाङ्गोलान् दशाङ्गोलामातिष्ठादातिष्ठद्दशाङ्गोलाम् दशाङ्गोलामिति दश अंगुलम ओ